ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ ವಿಶ್ವ ತಂದೆಯರ ದಿನದ ಶುಭಾಶಯಗಳು ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ವಿಡಿಯೋವನ್ನು ಶುರು ಮಾಡೋಣ ಇಂದು ನಾವು ದಿವಾಕರ ದೇವರ ಮಂತ್ರವನ್ನು ಕೇಳುತ್ತಿದ್ದೇವೆ ಈ ಮಂತ್ರದ ಹೆಸರು ಸಂಕಟನಾಶಕ ದಿವಾಕರ ಮಂತ್ರ ಈ ಮಂತ್ರ ತುಂಬಾ ಹುಡುಕಿದ ನಂತರ ಸಿಕ್ಕಿರುವುದು ಈ ಮಂತ್ರ ಏಳು ಜನ್ಮಗಳ ಪಾಪವನ್ನು ತಕ್ಷಣ ನಾಶ ಮಾಡುತ್ತದೆ ಸಂಕಟಗಳನ್ನು ನಾಶ ಮಾಡುತ್ತದೆ ಹಾಗೂ ಆಪತ್ತಿನಿಂದ ರಕ್ಷಣೆ ಕೊಡುತ್ತದೆ ಮಂತ್ರ ಕೇಳುವ ಮುಂಚೆ ದೇವರಿಗೆ ನೈವೇದ್ಯ ಅರ್ಪಿಸುವ ಎಲೆಯಲ್ಲಿ ಉಪ್ಪನ್ನು ಯಾಕೆ ಹಾಕಬಾರದು ಎಂದು ತಿಳಿದುಕೊಳ್ಳೋಣ ಸಾಮಾನ್ಯವಾಗಿ ಮನುಷ್ಯರು ಊಟ ಮಾಡುವಾಗ ಎಲೆಯಲ್ಲಿ ಮೊದಲು ಸ್ವಲ್ಪ ಉಪ್ಪನ್ನು ಹಾಕಿಕೊಳ್ಳುತ್ತಾರೆ ಯಾವುದಾದರೂ ಸಾಂಬಾರಲ್ಲಿ ಅಥವಾ ಪಲ್ಯದಲ್ಲಿ ಉಪ್ಪು ಕಡಿಮೆಯಾದರೆ ಉಪ್ಪು ಬೆರೆಸಿ ಅದನ್ನು ಸರಿ ಮಾಡಿಕೊಳ್ಳಲಿ ಎಂದು ಉಪ್ಪನ್ನು ಹಾಕಿಕೊಳ್ಳುತ್ತಾರೆ ಆದರೆ ನೈವೇದ್ಯದ ಎಲೆಯಲ್ಲಿ ಉಪ್ಪನ್ನು ಹಾಕುವುದಿಲ್ಲ ಹಾಕಲೂ ಬಾರದು ಏಕೆಂದರೆ ಉಪ್ಪಲ್ಲಿ ಪೃಥ್ವಿ ತತ್ವ ಮತ್ತು ಅಪ್ ಅಂದರೆ ಜಲತತ್ವ ಹೆಚ್ಚಿನ ಪ್ರಮಾಣದಲ್ಲಿ ಇರುತ್ತದೆ ಈ ಎರಡೂ ತತ್ವಗಳು ರಜೋಗುಣವನ್ನು ಆಕರ್ಷಿಸುತ್ತವೆ ಅಂದರೆ ಕ್ರೋಧದ ಗುಣವನ್ನು ಆಕರ್ಷಿಸುತ್ತವೆ ಹಾಗಾಗಿ ದೇವರ ನೈವೇದ್ಯದ ಎಲೆಗೆ ಉಪ್ಪನ್ನು ಹಾಕಬಾರದು ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಛಾಯಾಪುತ್ರ ಶನಿದೇವರು ಯಾವ ರಾಶಿಯ ಅಧಿಪತಿ ಎಂದು ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ ಕುಂಭರಾಶಿಯ ಅಧಿಪತಿ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಸುಮಿತ್ರಾ ಸುಮಿತ್ರಾ ಸುಮ ಅವರೇ ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿ ಹಾಗೂ ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡಬೇಡಿ ಎಂದು ಹೇಳುತ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡೋಣ ದಿವಾಕರದಲ್ಲಿ ದಿವಾ ಎಂದರೇನು ಎ ರಾತ್ರಿ ಬಿ ಬೆಳಿಗ್ಗೆ ಸಿ ಕತ್ತಲೆ ಡಿ ಬೆಂಕಿ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವೀಡಿಯೋದಲ್ಲಿ ಹೇಳುತ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಸಂಕಟನಾಶಕ ದಿವಾಕರ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಸಂಕಟನಾಶಕ ದಿವಾಕರಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ಓಂ ಆದಿದೇವ ನಮಸ್ತುಭ್ಯಂ ಸಪ್ತ ಸಪ್ತೇ ದಿವಾಕರ त्वं रवेतार यस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतार यस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकर त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकर त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकर त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकर त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकर त्वं रवेतार यस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकर त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतार यस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतार यस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतार यस्वास्मा स्मात् सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतार यस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतार यस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकर त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकर स्वम्रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वयं रवेतार यस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकर त्वं रवेतार यस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकर त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतार यस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकर त्वं रवेतार यस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकर त्वं रवेतारयस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतार यस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकर त्वं रवेतार यस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात् सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात् सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकर त्वं रवेतारयस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वम्रवेतारयस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वमरवेतारयस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वमरवेतारयस्वास्मा स्मात् सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वयं रवेतारयस्वास्मा स्मात् सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वमरवेतारस्वास्मा स्मात् सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वमरवेत्तारयस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वम्रवेतारयस्वास्मा स्मात् सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वमरवेतारयस्वास्मा स्मात् सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात् सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वमरवेतारयस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकर त्वं रवेतारयस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वमरवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वमरवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वमरवेतारयस्वास्मा स्मात् सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वयं रवेतारयस्वास्मा स्मात् सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वमरवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वमरवेतारयस्वास्मा स्मात् संसारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वयं रवेतारयस्वास्मा स्मात् संसारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात् सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात् सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वमरवेतारयस्वास्मा स्मात् सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वयं रवेतारयस्वास्मा स्मात् सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकर त्वं रवेतारयस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकर स्वम्रवेतारयस्वास्मा स्मात् सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वयं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वम्रवेतारयस्वास्मा स्मात् सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वयं रवेतारयस्वास्मा स्मात् सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वमरवेतारस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वयं रवेतारयस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वमरवेतारयस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वमरवेतारयस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात् सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात् सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वम्रवेतारयस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वमरवेतारयस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात् सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा त्वं रवेतारयस्वास्मा स्मात् सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वमरवेतारवास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वं रवेतारयस्वास्मा स्मासं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते दिवाकरा स्वं रवेतारयस्वास्मा स्मात्सं सारसागरात् ॐ आदिदेवनमस्तुभ्यं सप्त सप्ते निवाकरा त्वं रवेतारयस्वास्मा स्मात्सं